International lab facility. Student-lead startups. Great academic exposure. KL, deemed to be university. ब्रह्मणो वेद अमृतेना उदाम्बरिणवाभिरेवैनं देवताभिवृध्यते दिवे दिवे नमस्कुर्यान्नास्त्रीयस्याप्यै सर्वस्य सर्वमेव तेना आप्नोति सर्वं जयते शतं जीव शरदो वर्धमानैत्यभिधिकमो भवति शतमिति शतं दीर्घमायुः भवति शतमनन्दं भवति शतमैश्वरी करतलकमले सर्वनादानलक्ष्मीः द्वादण्डे वीरलक्ष्मीः हृदय सरसिजे भूतकारुण्यलक्ष्मीः श्रियकान्ताय कल्याणनिधयेर्तिराम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् सौज्ञानं विज्ञानं प्रज्ञानं ज्ञानदभयानदावत्सरे अलम्वेलमङ्गा पद्मावती समेत लक्ष्मी प्रसन्न वेङ्कटेश्वर स्वामी देवता संपूर्ण अनुग्रह प्रसादेन राजद्वारे राजमुखे यशोदिग्विजय सिद्धिरस्तु सततं शुभ परंपराभिवृद्धिरस्तु दीर्घसुमंगली भव गृहे धनधान्य समृद्धिरस्तु संपूर्ण आरोग्य सिद्धिरस्तु सकल विद्या पारंगता सिद्धिरस्तु मनोवांछा बल सिद्धिरस्तु शतमानं भवति शतायः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठते। ओम ध्रुवन्ते राजा वरुणो ध्रुवन्ते वो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवेण हविषा ध्रुवा पृथिवी ध्रुवं विश्वमुदं जगतो ध्रुवा पर्वतायमे ध्रुवो राजा विशाव्यम् इहैवैदिमाव्यतिष्ठाः पर्वत इव विचातलिः इन्द्रैवेह ध्रुवस्तिष्ठा। ओम शिवाय स्वाहा ओम ब्रह्मणे नमः। तांबूला सकलोपचार पूजा प्रकल्पयामि मंगलनीराजनंतर श्रेयामि रामाय रामभद्राय रघुनाथाय नाथाय सीताय नमो वयं वै श्रवणाय कुर्महे समे कामान्।
మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి, లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో చేయండి అండ్ లింక్ డిస్క్రిప్షన్ లో ఉంది.